तिष्ठतु कंठे वसवस्तिष्ठन्तु पक्षे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोस्कन्धादित्यो तिष्ठेता कर्णयोरश्विनौ तिष्ठेता ललाटे रुद्रास्तिष्ठन्तु मूर्ध्नादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतशूले तिष्ठतु पार्श्वजो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिस्सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु सर्वे शृङ्गेषु सर्वा देवता यथा स्थानम् तिष्ठन्तु मागुं रक्षन्तु अग्निर्मे वाचिश्रितः वा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रुतः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रुताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रुताः शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रुताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे मणे श्रितः मधुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्यर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा मनात्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्महात्मा पुनरायुरागात् पुनर्प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनस्तुच्छन्दः सङ्गर्षनमोऽस्वरूपो योजावादित्यः परमपुरुषस्व ये रुद्रो देवता नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्भसदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यान्नमः दर्शपूर्णमासात्मने दर्जनेभ्यान्नमः चातुर्मास्यात्मने मध्यमाभ्यान्नमः निरोधमशुबन्धात्मने अनामिकाभ्यान्नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यान्नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यान्नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वशट् निरोधमशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषट् सर्वकृत्वात्मने अस्त्राय भटे भोद्भवस्तुवरोभिषिग्रन्थः ध्यानम् आपादाय
ಶ್ರೀರುದ್ರಸೂಕ್ತ ಪ್ರಕಟಿತ ವಿಭವಾನ ಪ್ರಯಚ್ಛಂತು ಸೌಖ್ಯಂ.